वो वो विश्वतस्परि परि विश्वतो वो विश्वतस्परि परि विश्वतो विश्वतस्परीन्द्रमिन्द्रम् परि विश्वतो विश्वतस्परीन्द्रम् परेन्द्रमिन्द्रम् परि परेन्द्रम् नरो नर इन्द्रम् परि परेन्द्रम् नरः विश्वकर्मन् नर इन्द्रमिन्द्रम् नरो विश्वकर्मन् नरो विश्वकर्मन् विश्वकर्मन् नरो नरो विश्वकर्मन् हविषा हविषा विश्वकर्मन् नरो नरो विश्वकर्मन् हविषा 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 विश्वकर्मन् विश्वकर्मन् हविषा वावृधानो वावृधानो हविषा विश्वकर्मन् विश्वकर्मन् हविषा वावृधानो विश्वकर्मन्निधि विश्वकर्मन् वावृधानो वावृधानो हविषा हविषा वावृधानो विश्वकर्मन् विश्वकर्मन् वावृधानो हविषा हविषा वावृधानो विश्वकर्मन् वावृधानो विश्वकर्मन् विश्वकर्मन् वावृधानो वावृधानो विश्वकर्मन् हविषा हविषा विश्वकर्मन् वावृधानो वावृधानो विश्वकर्मन् हविषा विश्वकर्मन् हविषा हविषा विश्वकर्मन् विश्वकर्मन् हविषा वर्धनेन वर्धनेन हविषा विश्वकर्मन् विश्वकर्मन् हविषा वर्धनेन विश्वकर्मन्निधि विश्वकर्मन् हविषा वर्धनेन वर्धनेन हविषा हविषा वर्धनेन